गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ब्रह्मणस्पदान् शृण्वन्नोतिभिश्चेदसा श्रीमहागणाधिपतये नमः मनसा स्मरामि श्रीभ्रमराम्बा समेत मल्लिकार्जुनस्वामिने नमः ध्यानम् श्रीशैले स्वर्णशृङ्गे मणिगणरचिते कल्पवृक्षालिशीते स्फीते सौवर्णरत्नस्फुरितनवग्रे दिव्यपीठे शुभार्हे आसीनः सोमचूडः सकरुणजन साङ्गनस्मेरवक्त्रः शम्भुश्री भ्रामरीश प्रकटित विभवो देवता सार्वभौमः या योगी बृंद हृदयाम्भुजराजहंसी मन्दस्मितस्मितमुखी मधुकैटभग्नि विघ्नान्धकारपटभेदपटीयसी सा मूर्तिः करोतु कुतुकं भ्रमराम्बिकायाः श्री भ्रमराम्बा समेत मल्लिकार्जुन स्वामिने नमः ध्यायामि आवाहयामि रत्नसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि उपचारिक स्नानं नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च भ्रमराम्बा समेत मल्लिकार्जुन स्वामिने नमः शुद्धोरक स्नानं समर्पयामि अनन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रार्थे अक्षतान् समर्पयामि शिवसूत्रार्थे अक्षतान् समर्पयामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् मृत्योर्मृक्षीयमामृतात् शुचिर्विभूतिं धारयामि गन्धद्वारां दुरादर्शां नित्यपुष्टां करीशनी ईश्वरीगुं सर्वभूतानां तामिशो बक्वये श्रियं श्रीगन्धान् धारयामि आयनेते परायणे दूर्वारोहन्तु पुष्पनेः गदाश्च पुण्डरीकानि समुद्रस्य ग्रहायिमे धवलाक्षतान् समर्पयामि अलङ्करणार्थम् आभरणार्थं हरिद्रादिकुङ्कुमचूर्णानि समर्पयामि ॐ भवाय देवाय नमः शर्वाय देवाय नमः ॐ ईशानाय देवाय नमः ॐ पशुपतेर्देवाय नमः ॐ रुद्राय देवाय नमः ॐ रुद्राय देवाय नमः ॐ भीमाय देवाय नमः ॐ महतो देवाय नमः ॐ भवस्य देवस्य पत्न्यै नमः ॐ शर्वस्य देवस्य पत्न्यै नमः ॐ ईशानस्य देवस्य पत्न्यै नमः ॐ पशुपतेर्देवस्य पत्न्यै नमः ॐ रुद्रस्य देवस्य पत्न्यै नमः ॐ रुद्रस्य देवस्य पत्न्यै नमः ॐ भीमस्य देवस्य पत्न्यै नमः ॐ महतो देवस्य पत्न्यै नमः प्रतलं त्रिगुणाकारं त्रिनेत्रं चित्रयायुधम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः पूजां करिष्यामि नानाविधपरिमलपत्रपुष्पाणि बिल्वदलानि समर्पयामि धूपं वनस्पतिरसोपेतो गन्धाढ्यो धूपोत्तमः अग्रयः सर्वदेवानां धूपोऽयं प्रतिगृह्यत ॐ धूरसि धूर्वधूर्वन्तं धूर्वतं योऽस्मान् धूर्वदिदं धूर्वयं वयं धूर्वामः दिव्य परिमल धूपमाघ्रापयामि साक्षात् प्रत्यक्ष दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यम्